आचमनीयं समर्पयामि औपचारिकेण स्नानं समर्पयामि ॐ आपोहिष्ठावजो भवस्तानभूर्जे दधातन महेरणा चक्षसे शोभश्चिवदमोरधस्तस्य भाजयदेहनः शरीरव मातरः तस्मारङ्गमामभोजश्चक्षजा जजन्वथ आपो जन यथा जनः स्नानं समर्पयामि ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाम्बुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहते एतावानस्य महिमा अतोऽज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्भवदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् साधनानथने अभि तस्मात् विराट जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमदस्यासीदाज्यं ग्रीष्म इद्मश्चरद्धभिः सप्तास्यासन् परिधजः त्रिसप्त समिधः कृताः देवायज्ञं तन्वानाः अबद्धन् पुरुषं पशुं तन्यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवाजगन्त साध्यार्षजश्चजे तस्मात् यज्ञात् सर्वहुतः संवृतं वृषदाज्यम् पशुगुस्तागुश्चक्रे वाजव्यान् आरण्यान् ग्राम्याश्चजे तस्मात् यज्ञात् सर्वहुतः अर्धस्सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वाजायन्त ये केचो भजाततः गावोह जज्ञिरे तस्माज्जाता अजावजः यत्पुरुषं जदधु कथिताव्यकल्पयन् मुखङ्गिमस्य कौ बाहु काभूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकान् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं समदस्तु भारे सर्वाणि रूपाणि विदच्य धीरः नामानि कृत्वाभिवदनजदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिहश्चदस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्थाय नाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमे